ॐ सर्वत्र गोविन्दनाम सङ्कीर्तनं। गोविन्दा गोविन्दा नारायणाखिल गुरो भगवन् नमस्ते। 87வது தசகம் குச்சேலோபாக்கியானம் முதல் ஸ்லோகம். कुचेलनामा भवतः सधीर्यतां गतः स सान्दीपनिमन्दिरे द्विजः त्वदेकरागेण धनादि निःस्पृहो दिनानि निन्ये प्रशमि गृहाश्रमी. இரண்டாவது ஸ்லோகம். समानशीलापि तदीयवल्लभा तथैव नोचित्त जयं समेयुषीं कदाचिदूचे बत वृत्तिलब्धये रमापति किं न सखा निषेव्यते. மூன்றாவது ஸ்லோகம். इतीरितोऽयं प्रियया क्षुधार्तया जुगुप्समानोऽपि धने मदावहे तदा त्वदालोकन कौतुकाद्ययौ वहन् पटान्ते पृथुकानुपायनम्. நான்காவது ஸ்லோகம். गतोऽयमाश्चर्यमयी भवत्पुरीं गृहेषु शैब्या भवनं समेयिवान् प्रविश्य वैकुण्ठमिवापनिर्वृतिं तवाति सम्भावनयातु किं पुनः. ஐந்தாவது ஸ்லோகம். प्रपूजितं तं प्रियया च वीजितं करे गृहीत्वा कथय पुरा कृतं यदिन्दनार्थं गुरुदारचोदितैः अपर्तुवर्षं तदमर्षिकानने. ஆறாவது ஸ்லோகம். त्रपाजुषोऽस्मात् पृथुकं बलादथ प्रगृह्य मुष्टौ सकृदाशिते त्वया कृतं कृतं नन्दीयतेति सम्भ्रमाद्रमा किलोपेत्यकरं रुरोधते. ஏழாவது ஸ்லோகம். भक्तेषु भक्तेन स मानितस्त्वया पुरीं वसन्नेकनिशां महासुखं बतापरेद्युद्रविणं विनाययौ विचित्रस्वरूपस्तव खल्वनुग्रहः. எட்டாவது ஸ்லோகம். यदि ह्ययाचिष्य मदास्य दच्युतो वदामि भार्यां किमिति व्रजन्नसौ त्वदुक्तिलीलास्मितमग्नधी पुनः क्रमादपश्यन् मणिदीप्रमालयाम्. ஒன்பதாவது ஸ்லோகம். किं मार्गविभ्रंश इति भ्रमन् क्षणं गृहं प्रविष्ट स ददर्श वल्लभां सखी परीतां मणिहेम भूषितां बुबोध च त्वत्करुणा महाद्भुताम्. கடைசி ஸ்லோகம் 10வது ஸ்லோகம். सरत्नशालासु वसन्नपि स्वयं समुन्नमद्भक्तिभरोमृतं ययौ त्वमेव मा पूरितभक्तवाञ्छितो मरुत्पुराधीश हरस्व मे गदान्. ॐ सर्वत्र गोविन्दनाम सङ्कीर्तनं. गोविन्दा गोविन्दा नारायणाखिल गुरो भगवन् नमस्ते.